स्तोत्र आत्र शिवाय रुद्राय नम ओङ्काररूपिणे भक्तस्थलस्वरूपाय शिवलिङ्गाय ते नमः गजचर्माम्बरभृते व्याघ्रचर्मधराय ते महेशस्थलरूपाय शिवलिङ्गाय ते नमः सकपर्दिने सकलाय ककुद्भिध्वजशोभिने प्रसादस्थलरूपाय शिवलिङ्गाय ते नमः नमः परमात्मने तु प्राणलिङ्गस्थलात्मने शुद्धस्फटिकवर्णाय शिवलिङ्गाय ते नमः नीलकण्ठाय नित्याय निर्मलाय परात्मने शरणस्थलरूपाय शिवलिङ्गाय ते नमः त्रिशूलमृगहस्ताय कुठारभयपाणये शिवलिङ्गैकरूपाय शिवलिङ्गाय ते नमः नमो दक्षमकान्ताय नमोन्धकविघातिने नमः सर्वज्ञरूपाय शिवलिङ्गाय ते नमः पार्वतीशाय भूतवे पराय परमेष्टिने नमस्ते नित्यतृप्ताय शिवलिङ्गाय ते नमः नमस्ते वेदरूपाय नमः कथानिषाङ्गिने नमस्त्वनादिबोधाय शिवलिङ्गाय ते नमः नाटिताखिलभूताय नगजार्धशरीरिणे नमः स्वतन्त्रतन्त्राय शिवलिङ्गाय ते नमः शशाङ्कचूडाय शशाङ्कायुतरोषि चुक्तशक्ते नित्यं शिवलिङ्गाय ते नमः नमः कैलासवासाय नमस्ते पुरगातिने नमोस्त्वनन्तशस्ताय शिवलिङ्गाय ते नमः